वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः प्रथमतः स्वागतं याहरामि। अहं एसएलपी आञ्जनेय शर्मा। अद्य परिभाषाद्वयम् अध्यापयामि। तच्च परिभाषाद्वयम् एकयोगनिर्दिष्टानां सहवाप्रवृत्तिः सहवानिवृत्तिः इति क्वचिदेकदेशोऽप्यनुवर्तते इति च। एतत् परिभाषाद्वयम् अपि अल्पकायं, तत्र विवरणीयाः अंशाः अल्पाः वर्तन्ते इति कृत्वा परिभाषाद्वयं स्वीकृतं। प्रथमतः एकयोगनिर्दिष्टानां सहवाप्रवृत्तिः सहवानिवृत्तिः इति परिभाषां व्याख्याय अनन्तरं क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषां व्याख्यास्यामि। तत्र आदौ पाठ्यांशस्य मुख्याः अंशाः एवं सन्ति। एकयोगनिर्दिष्टानाम् इति परिभाषायाः अवतरणिकाग्रन्थविचारः, परिभाषायाः अर्थः, प्रकृते समन्वयः, परिभाषायाः मूलम् इत्याद्यंशाः। आर्धधातुकस्येड्वलादेः इत्यत्र त्यम् इड्ग्रहणम् एतत् परिभाषा ज्ञापकम् इति केचन वदन्ति तन्नयुक्तम् इति प्रतिपादनम्। क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषा विषयेपि अवतरणिकाग्रन्थविचारः, परिभाषार्थः, क्वचिदेकदेशानुवृत्तिः क्वचित् समुदायानुवृत्तिः इत्युक्ते कथं व्यवस्था, कुत्र एकदेशानुवृत्तिः कुत्र समुदायानुवृत्तिः, कथं व्यवस्था कार्या इत्यादयः अंशाः अत्र प्रधानतया परिशील्यन्ते। इदानीम् एकयोगनिर्दिष्टानाम् इति परिभाषाविषये विचारः। एतावत्पर्यन्तं पूर्वपाठे अनिनस्मिन् ग्रहणान्यर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति इति परिभाषा अर्थ उदाहरणादिभिः सह स्पष्टतया ज्ञाता। अधुना अद्य पाठे एकयोगनिर्दिष्टानाम् इति परिभाषां, क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषाञ्च अध्यापयामि। आदौ एकयोगनिर्दिष्टानाम् इति परिभाषा विषये व्याख्यानं करोमि। इदानीम् एकयोगनिर्दिष्टानाम् इति परिभाषायाः अवतारिकाग्रन्थविचारः। तत्र लिङ्सिचावात्मनेपदेषु इति सूत्रमस्ति। तस्य इक्समीपात् धलः परौ आत्मनेपदपरकौ झलादि लिङ्सिचौ कितौ स्तः इति अर्थः। भित्सिष्टा इत्यादीनि उदाहरणानि। तदनन्तरसूत्रम् उश्च इति। तस्मिन् सूत्रेपि लिङ्सिचावात्मनेपदेषु इति सूत्रस्थं लिङ्सिचौ इति पदम् आत्मनेपदेषु इति पदञ्च अनुवर्तते, कितवित्यप्यनुवर्तते। तथा च रुवर्णान्ताद्धातोः परौ आत्मनेपदपरकौ झलादि लिङ्सिचौ कितौ भवतः इति सूत्रस्य अर्थः फलति। अस्य सूत्रस्य उदाहरणानि तु कृषिष्ट इत्यादीनि इति स्थितिः। परन्तु अत्र काचन शङ्का वर्तते। लिङ्सिचावात्मनेपदेषु इति सूत्रस्थम् आत्मनेपदेषु इति पदमेव उश्च इति सूत्रस्य अतिसन्निहितं वर्तते। अतः आत्मनेपदेषु इति पदमेव उश्च इति सूत्रे अनुवर्तेत, न तु लिङ्सिचौ इति व्यवहितत्वात्। तेन कृषिष्ट इत्यादावेव उश्च इति सूत्रं प्रवर्तते इति नियमः न स्यात्। एवं क्वचित् अतिप्रसङ्गश्च भवेत् इति शङ्का। एतत् शङ्का समाधानाय एषा परिभाषा अवतारिता।
ग्रंथकृता परिभाषेन्दुशेखरे एकयोगनिर्दिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः इति। अत्र परिभाषायाः अर्थः प्रथमतः ज्ञातव्यः। एकयोगनिर्दिष्टानाम् इत्यत्र योगशब्दः सम्बन्धार्थकः न तु सूत्रपर्यायः। क्वचित् योगविभागः इत्यादौ योगशब्दः सूत्रपर्यायतया प्रयुज्यते व्याख्यातृभिः, परन्तु अत्र परिभाषायां योगशब्दः सम्बन्धार्थकः। तेन एकयोगनिर्दिष्टानाम् इत्यस्य अयम् अर्थः एकत्र योगः सम्बन्धः तेन निर्दिष्टानाम् एकान्वितानाम् इत्यर्थः। वा शब्दश्च एव अर्थकः न तु विकल्पार्थकः व्याख्यानात्। अपि च वास्याद् विकल्पोपमयोः एवार्थेऽपि समुच्चये इति कोशाच्च। अतश्च वा शब्दः अत्र एवार्थकः। अनन्तरं प्रवृत्तिः इत्यस्य उत्तरसूत्रेषु सम्बन्धः अनुवृत्तिः इत्यर्थः। निवृत्तिः इत्यस्य उत्तरसूत्रेषु असम्बन्धः अननुवृत्तिः इति अर्थः। एवञ्च एकत्र अन्वितानां पदानां सहैव अनुवृत्तिनिवृत्ति भवतः। न तु एकदेशस्य अनुवृत्तिः एकदेशस्य निवृत्तिः इत्येवं रूपेण न भवति। यदि अनुवर्तेते सहैव अनुवर्तेते, यदि निवर्तेते सहैव निवर्तेते इति परिभाषायाः अक्षरानुगुणः अर्थः। तेन इक्समीपात् धलः परौ आत्मनेपदपरकौ झलादि लिङ्सिचौ कितौ भवतः इत्यर्थबोधके लिङ्सिचावात्मनेपदेषु इति सूत्रे कित्वे अन्वितार्थबोधकयोः लिङ्सिचौ आत्मनेपदेषु इति पदयोः उश्च इति उत्तरसूत्रे सहैव अनुवृत्तिः भवति, न तु लिङ्सिचौ इत्येतद्रहितस्य आत्मनेपदेषु इत्येतन्मात्रस्य। परस्परान्वितार्थकपदानां सहैव अनुवृत्ति निवृत्ति इति एतत् परिभाषायाः फलितार्थः इति पूर्वमेव ज्ञातं खलु। इदानीम् अत्र लिङ्सिचौ आत्मनेपदेषु इति पदद्वयम् एकत्र अन्वितार्थकम् इत्युक्ते अस्माभिः एवं ऊहितुं शक्यते। लिङ्सिचावात्मनेपदेषु इति सूत्रम् आत्मनेपदपरक लिङ्सिचौ उद्दिश्य कित्वं विधत्ते। अतश्च कित्वे विधेये उद्देश्यतया अन्वयं प्राप्नुतः लिङ्सिचौ आत्मनेपदेषु इति पदद्वयम्। अतः उद्देश्यत्वेन अन्वित अर्थबोधकत्वात् पदद्वयमपि अन्वितार्थबोधकम्। अतः तत्र तयोः एकदेशः अनुवर्तते एकदेशः निवर्तते इति न, द्वयोः अपि सहैव अनुवृत्तिः भवति इति अस्माभिः ज्ञातुं शक्यते। अत्र परिभाषायां मूलं किम्? अन्यत्र उच्यते खलु एषा परिभाषा ज्ञापकसिद्धा लोकन्यायसिद्धा वाचनिकी इत्यादि। एवमेव अस्यां परिभाषायां किं मूलं, कीदृशी एषा परिभाषा इति इत्युक्ते एषा न्यायसिद्धा लोकन्यायसिद्धा परिभाषा इति अस्माभिः ज्ञातुं शक्यते। कथमित्युक्ते लोके एककार्यनियुक्ताः कर्मचारिणः सहैव कार्ये प्रवर्तन्ते सहैव निवर्तन्ते च। एवमेव शास्त्रेपि एकत्र अन्वितार्थकतया निर्दिष्टाः शब्दाः सहैव उत्तरसूत्रे
అనువర్తంతే सहैव उत्तरसूत्रात् निवर्तन्ते च इति युक्तिः अस्यां परिभाषायां मूलम्। अर्थात एषा परिभाषा लोकन्यायसिद्धा इति उक्तं भवति। आर्धधातुकस्येड्बलादेः इत्यत्रत्यम् इड्ग्रहणम् एतत् परिभाषायाः ज्ञापकम् इति केचन वदन्ति। तत् कथम् इति पश्यामः। केचित्तु आर्धधातुकस्येड्बलादेः इत्यत्रत्यम् इड्ग्रहणम् अस्याः परिभाषायाः ज्ञापकम् इति वदन्ति। कथमिति चेत् आर्धधातुकस्येड्बलादेः इति सूत्रे इड्ग्रहणं नापेक्षितं। यतोहि पूर्वत्र नेड्वसीकृति इति सूत्रं वर्तते। न इट् वसी कृति तस्मिन् सूत्रे इट् पदं श्रूयते खलु, तत् पदम् अत्र अनुवर्तते। अतश्च नेड्वस् कृति इति सूत्रात् अनुवर्तनेनैव सिद्धे अस्मिन् सूत्रे पुनः इड्ग्रहणं किमर्थं? व्यर्थं। व्यर्थं सत् ज्ञापयति एकयोग निर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति। तथा सति नेड्वसीकृति इति सूत्रे इट् पदं नया सह संबद्धं वर्तते। वशादेः कृतः इट् न स्यात् इति। नया संबद्धम् इट् पदं यदि उत्तरत्र अनुवर्तते तर्हि नया संबद्धमेव अनुवर्तेत, नैरहितं केवलम् इट् पदं नैव अनुवर्तनार्हं भवति। पुगन्तलघूपधस्य च इति सूत्रेण उपधागुणः प्राप्नोति। अरण् इष् अम् एवं कण् इत् आ एवं भौ इत् आ इत्यादावपि सर्वत्रापि पुगन्तलघूपधस्य च इति सूत्रेण उपधागुणः प्राप्नोति। तद् वारणार्थं देधीवेवीटाम् इति सूत्रे दीधीवेवीटाम् इति सूत्रे इड्ग्रहणम् अपेक्षितं खलु, कथं शक्यमकर्तुम् इत्युच्यते भवता इति तद्भाष्यस्य तत्प्रश्नस्य अथवा प्रश्नभाष्यस्य आशयः। अनन्तरं भाष्यकारेण समाधानमुक्तम्। आर्धधातुकस्येड्बलादेः इत्यत्र नेड्वसी कृति इत्यतः इडिति वर्तमाने पुनः इड्ग्रहणस्य प्रयोजनम् एवं वर्तते। इडेव यथा स्यात् यदन्यत् प्राप्नोति तत् मा भूत् इति। तत्र नेड्वसीकृति इति सूत्रात् इड्ग्रहणे अनुवर्तमाने पुनः इड्ग्रहणं किमर्थं कृतम् इत्युक्ते अत्र इट् इकाररूप एव भवति, तत्र अन्यद् यत् प्राप्नोति तत् किमपि न भवति, इट् इडेव भवति इति तद्भाष्यस्य अभिप्रायः। तत्र अनन्तरं प्रश्नः कृतः, किञ्च अन्यत् प्राप्नोति गुणः इत्युक्तम्। तथा च अरण् इष् अम् रन् इत् आ इत्यादौ पुगन्तलघूपधस्य च इति सूत्रेण गुणः प्राप्नोति। तादृशगुणरूपविकारः न भवति। यत्र इडागमः भवति स आर्धधातुकस्येड्बलादेः इति सूत्रेण इडागमः भवति, स इडागमः इकाररूपेणैव श्रूयते, गुणवृद्ध्यादि रूपविकारं न प्राप्नोति इति बोधनाय पुनः आर्धधातुकस्येड्बलादेः इति सूत्रे इट् पदम् उपात्तम् इति तद्भाष्यस्य आशयः। एवं इड्ग्रहणानुवर्तनेनैव सिद्धे पुनरिड्ग्रहणं गुणादिविकाराभावार्थम् इत्युक्त्वा दीधीवेवीटाम् इति सूत्रस्थस्य इड्ग्रहणस्य प्रत्याख्यानपरं यद् भाष्यं वर्तते तेन सह विरोधो भवति। यदि वयम्
आर्धधातुकस्येड्वलादेः इति सूत्रस्थ इड्ग्रहणेन इमां परिभाषां ज्ञापयामः। तत्र यदि इड्ग्रहणस्य प्रयोजनान्तरं यदि अस्ति सत्यन्यस्मिन् प्रयोजने ज्ञापकत्वं न भवति। अत्र इड्ग्रहणस्य प्रयोजनान्तरम् उक्तं भाष्यकारेण गुणादिविकार अभावार्थम् इति, तर्हि तस्य भवदुक्तरीत्या ज्ञापकत्वं कथं भवति? अतः इड्ग्रहणस्य प्रकृतपरिभाषा ज्ञापकत्वं न सम्भवति इत्युक्तम्। तर्हि आर्धधातुकस्येड्वलादेः इति सूत्रे इड्ग्रहणस्य एतादृशप्रयोजनम् अस्ति चेत् आर्धधातुकस्येड्वलादेः इति सूत्रे नयः अभावार्थम् इति न, नयः निवृत्त्यर्थम् इड्ग्रहणम् इति न, किन्तु विकार वारणार्थं गुणादि विकार वारणार्थमेव पुनरिड्ग्रहणं। तर्हि नयः निवृत्तिः कथं भवति? तथा सति नेड्वसिकृति इति सूत्रात् नेति पदम् अनुवर्तते खलु इत्युक्ते तत्र स्वरितत्वं नास्ति, अतः स्वरितत्वाभावात् न पदं निवर्तते इति अभिप्रायेण एवं ग्रन्थकारेण अत्र प्रतिपादनं कृतम्। अतः एतद्ग्रन्थकाररीत्या आर्धधातुकस्येड्वलादेः इति सूत्रस्थ इड्ग्रहणं परिभाषाज्ञापकम् इति वक्तुं न शक्यते इति भावः। इदानीं दीधीवेवीटाम् इति सूत्रभाष्य विरोधात् ज्ञापकत्वं न भवति इति पूर्वं प्रतिपादितम्। इदानीम् अन्यथापि उच्यते, तत्र ज्ञापकत्वं न सम्भवति इत्येव, तत्र युक्त्यन्तरमपि उच्यते। वस्तुतः आर्धधातुकस्येड्वलादेः इति सूत्रस्थम् इड्ग्रहणम् अस्याः परिभाषायाः ज्ञापकं न इत्यत्र युक्त्यन्तरं किमित्युक्ते, आर्धधातुकस्येड्वलादेः इति सूत्रस्थ इड्ग्रहणस्य नेड्वसीकृति इति सूत्रे भाष्ये प्रत्याख्यानं कृतम्। तत्र नेड्वसीकृति ततो वक्ष्यामि आर्धधातुकस्य वलादेः इडित्यनुवर्तते नेति निवृत्तम् इति एवं रीत्या तत्र भाष्यमस्ति। अतः नेड्वसीकृति इति सूत्रभाष्येण सह विरोधात् दीधीवेवीटाम् इति सूत्रस्थभाष्यम् एकदेशयुक्तिः। यदि इदानीं दीधीवेवीटाम् इति सूत्रे भाष्ये किमुक्तं, पुनरिड्ग्रहणस्य गुणादिविकार निवृत्तिः फलम् इत्युक्तम्। नेड्वसीकृति इति सूत्रे आर्धधातुकस्येड्वलादेः सूत्रस्थ इड्ग्रहणं तु प्रत्याख्यातम्। अतः नेड्वसीकृति इति सूत्रस्थ भाष्येण विरोधो भवति। यदि तत्र इड्ग्रहणस्य दीधीवेवीटाम् इति सूत्रस्थ प्रयोजनं यदि सिद्धान्ततया स्वीक्रियते तदा तेन भाष्येण सह विरोधः भवति इति कृत्वा दीधीवेवीटाम् इति सूत्रस्थं भाष्यम् एकदेशयुक्तिः इति अवश्यम् अंगीकार्यम्। अतः अतोपि हेतोः इड्ग्रहणस्य ज्ञापकत्वं न सम्भवति। तत्र इदानीम् इड्ग्रहणस्यैव भाष्यदृष्ट्या अभावात् तस्य प्रत्याख्यातत्वात् अत्र अन्या शङ्का अपि कर्तुं शक्येत। भोः, नेड्वसीकृति इति सूत्रभाष्य विरोधात् दीधीवेवीटाम् इति सूत्रभाष्यम् एकदेशयुक्तिः इति भवता उच्यते। तथा मास्तु। दीधीवेवीटाम् इति सूत्रभाष्य विरोधात् नेड्वसीकृति इति सूत्रस्थं भाष्यमेव एकदेशयुक्तिः भवतु इति कश्चित् वक्तुं प्रभवेत्, परन्तु तथा वक्तुं न शक्यते। नेड्वसीकृति इति सूत्रस्थं भाष्यम् इट् प्रकरणस्थम्, इडागम प्रकरणस्थम्।
इट्पदस्य विषये तत्रैव सूत्रे यत् भाष्यकारेण उक्तं तत् स्वप्रकरणस्थत्वात् स्व इत्युक्ते इडागमप्रकरणस्थत्वात् तत् प्रबलम् इडागमविषये यद्यदपेक्षितं तत्तत् सर्वं स्वप्रकरणे उच्यते सन्दर्भान्तरे तु सन्दर्भानुसारेण यत्किमपि उच्येत तत् सिद्धान्तभूतमेव इति वक्तुं न शक्यते स्वप्रकरणस्थं तु सिद्धान्तभूतम् इति प्रायशः वक्तुं शक्यते अतः नेड्वसीकृति इति सूत्रे इडागमप्रकरणे इड्विषये इत्युक्ते आर्धधातुकस्य इड्वलादेः इति सूत्रस्थ इड्विषये यदुक्तं भाष्यकारेण तद्भाष्यं प्रबलम् अतः एतद्विरोधात् दीधीवे वीटाम् इति सूत्रस्थं भाष्यमेव एकदेश्युक्तिः अतः तदनुसारेण इड्ग्रहणस्य ज्ञापकत्वकथनम् अयुक्तम् इति तस्य अभिप्रायः। किञ्च आर्धधातुकस्येड्वलादेः इति सूत्रे इट् शब्दं निवेश्य तेन इड्ग्रहणे अनुवर्तमाने पुनः इड्ग्रहणात् इडेव न तु तस्य गुणादिरूप विकारः इति नियमरूप यत्नाधिक्यम् आश्रित्य दीधीवे वीटाम् इति सूत्रस्थस्य इड्ग्रहणस्य प्रत्याख्यानं गुरुभूतम् अयुक्तञ्च इत्युक्ते ग्रन्थकारस्य कः आशयः आर्धधातुकस्येड्वलादेः इति सूत्रे इड्ग्रहणं प्रत्याख्यातम् इति पूर्वमुक्तं खलु तत्र इड्ग्रहणं निवेश्य पुनः इड्ग्रहणसामर्थ्यात् इट् इकाररूप एव भवति गुणादिविकारं न प्राप्नोति इति पुनः नियमादिरूप यत्नान्तरम् आश्रित्य दीधीवेवीटाम् इति सूत्रे इड्ग्रहणं प्रत्याख्यातम् इति स्वीकार्यं परन्तु एतत् सर्वं गुरुभूतम् अयुक्तम् इति प्रकृतग्रन्थकारस्य आशयः। क्वचिदेकदेशोऽप्यनुवर्तते इति न्यायेन नेड्वशीकृति इति सूत्रात् केवलम् इड्ग्रहणम् अनुवर्तते कदा यदा आर्धधातुकस्येड्वलादेः इति सूत्रे इड्ग्रहणं प्रत्याख्यातं तदा नेड्वसीकृति इति सूत्रात् इट् पदम् अनुवर्तते इति वक्तव्यम्। इड्ग्रहणानुवृत्तौ पुनः नै पदेन सम्बद्धमिति कृत्वा सहैव अनुवृत्तिः सहैव निवृत्तिः इति नियमात् केवलम् इड्ग्रहणस्य निवृत्तिः न भवति खलु इति शङ्का भवति परन्तु तथा नास्ति। क्वचित् एकदेशोऽप्यनुवर्तते इति परिभाषाम् आश्रित्य केवलम् इट् पदमात्रे स्मरितत्वप्रतिज्ञां कृत्वा तस्यैव अनुवृत्तिः स्वीक्रियते नयः निवृत्तिः अपि सिद्ध्यति अतः अतः आर्धधातुकस्येड्वलादेः इति सूत्रे इट् पदं नास्ति इति कृत्वा तत्र दीधीवे वीटाम् इति सूत्रे या कल्पना कृता तादृशकल्पना इदानीं न सम्भवति अतः तद्भाष्यम् एकदेशी भाष्यम्। तथा च आर्धधातुकस्येति सूत्रे इड्ग्रहणम् अनावश्यकम् इति भाष्यकाराशयः इति प्रकृतग्रन्थकृदाशयः। प्रकृतग्रन्थकृत् नागेशः परिभाषेन्दुशेखरकारः तस्य आशयः। अतः पूर्वोक्तरीत्या एषा परिभाषा न्यायसिद्धा एव न तु ज्ञापकसिद्धा इति सिद्धाम्। एषा परिभाषा भाष्योपारूढा इति इदानीं निरूपयामि। औतोंशसोः इति सूत्रे भाष्ये एषा परिभाषा निर्दिष्टा अस्ति। तत्र आ ओतः अंशसोः अमिशसि च परे ओकारस्य अथवा ओकारस्य अमिशसि च परे पूर्वप्रयोः स्थाने आकारादेशो भवति इति
अर्थः। एवम् उक्ते अम् द्विधा वर्तते, सुप्रत्ययेषु अम् वर्तते द्वितीयैकवचनम्, एवं लङादिषु मिप्रत्ययस्य यदा तस्थस्थमिपां तां तं तामः इति सूत्रेण अम् आदेशो भवति सः तिङ् रूपः अम् भवति। इदानीम् अत्र विशेष निर्देश अभावात् सुब्रूपः अम् गृह्यते वा तिङ्रूप अम् गृह्यते वा इत्युक्ते विशेषः नास्ति इति कृत्वा तिङ्रूपे अमिपरेपि औतोंशसोः इति सूत्रेण आकारादेशः प्राप्नोति। कथम् इत्युक्ते ची धातोः लङि उत्तमपुरुषैकवचने मिप्रत्यये तस्य अमादेशे धातोः अडागमे धातोः विकरणप्रत्यये श्नुप्रत्यये गुणे अचिनो अम् इति स्थिते इदानीम् अत्रापि ओकारः वर्तते, अम् परतया वर्तते। अतः यथा गो अम् इत्यत्र आकारादेशः भवति गाम् इति भवति, तथा अचिनो अम् इत्यत्रापि आकारे अचिनाम् इति अनिष्टरूपं प्राप्नोति, परन्तु अचिनवम् इति अस्माकम् इष्टम्। अतः तादृश अनिष्टवारणाय वार्तिककृता ओतस्तिङि प्रतिषेधः इति अत्र प्रतिषेधो वक्तव्यः इति वार्तिककृता उक्तम्। तत् प्रत्याख्यानाय भाष्यम् एवं प्रवृत्तमस्ति, भोः एवं वार्तिकं नापेक्षितं, सुबधिकारात् सिद्धं सुपि इति प्रकृतं वर्तते इत्युक्तम्। क्व प्रकृतम् इति एकदेशिना पृष्टे वासुप्यापिशलेः इति सूत्रे सुपि इति निर्दिष्टं वर्तते, अतः तस्मात् सुपि इत्यनुवर्तते। तच्च सुपि अमिपरे एव अयम् आकारादेशो भवति, न तु तिङि अमिपरे इति तत्र समाधानम् उक्तम्। अनन्तरं पुनः शङ्का कृता एकदेशिना, यदि सुपि इत्यनुवर्तते तर्हि इहापि विभाषा प्राप्नोति। वासुप्यापिशलेः इति सूत्रे सुपि इति वा इत्यनेन सम्बद्धं वर्तते, अतः यदि सुपि इति अत्र अनुवर्त्यते विभाषापदमपि अनुवर्त्येत। तथा सति अत्र औतोंशसोः इति सूत्रेण आकारादेशः विकल्पतया प्रसज्यते इति शङ्का कृता। तत्र समाधानमुक्तं, सुग्रहणम् अनुवर्तते, वाग्रहणं निवृत्तम्। कथं पुनः एकयोगनिर्दिष्टयोः एकदेशः अनुवर्तते एकदेशो न इति शङ्का कृता एकदेशिना। तत्र समाधानमुक्तं, एकयोगे च एकदेशानुवृत्तिः, अन्यत्रापि एकयोगे च एकदेशानुवृत्तिः अन्यत्रापि, एकयोगनिर्दिष्टानामपि एकदेशानुवृत्तिर्भवति, अन्यत्रापि न अवश्यम् इहैव। क्वान्यत्र अलुगुत्तरपदे इत्यतः अलुगधिकारः प्राक् अनङः, उत्तरपदाधिकारः प्रागङ्गाधिकारात् इति उक्तम्। इत्युक्ते अलुगुत्तरपदे इति सूत्रे अलुक्कु उत्तरपदे इति पदद्वयं निमित्तनिमित्तिभावसम्बन्धेन सम्बद्धं वर्तते। तथा सम्बद्धयोः पदयोः मध्ये अलुक्कु इति पदं किञ्चित् दूरम् अनुवर्तते, उत्तरपदे इति परं तु अन्यत्राप्यनुवर्तते इति तत्र निर्देशः कृतः। एतन्निरूपण प्रसंगे एतद्भाष्ये कथं पुनः एकयोगनिर्दिष्टयोः एकदेशः अनुवर्तते एकदेशो न इति कथनात् एकयोगनिर्दिष्टानां सहैव अनुवृत्तिः सहैव निवृत्तिः इत्यर्थबोधक परिभाषा भाष्ये अत्र प्रसंगात् प्रस्तुता वर्तते इति अस्याः परिभाषायाः
भाष्योपारूढत्वम् अस्ति इति अस्माभिः ज्ञातुं शक्यते। एवमेव दामहायनान्ताच्च इति सूत्रे भाष्येपि एषा परिभाषा स्पष्टम् उपलभ्यते। तत्र दामहायनान्ताच्च इति सूत्रे संख्यादेः इति वक्तव्यम् इति एकदेशिना पृष्टे भाष्यकारेण उक्तं न वक्तव्यं प्रकृतम् अनुवर्तते इति। अनन्तरं तेन पृष्टम् एकदेशिना क्व प्रकृतं संख्याव्ययादेर्ङीप् इति। अनन्तरं तेन पृष्टम् एकदेशिना यदि तदनुवर्तते अव्ययादेरपि प्राप्नोति इति शङ्का कृता। अनन्तरं भाष्यकारेण समाहितं नैष दोषः संख्यादेः इत्यनुवर्तते अव्ययादेरिति निवृत्तम् इति समाधानम् उक्तम्। अनन्तरं पुनः एकदेशिना शङ्का कृता कथं पुनः एकयोगनिर्दिष्टयोः एकदेशः अनुवर्तते एकदेशो न एकयोगनिर्दिष्टानामपि एकदेशानुवृत्तिर्भवति तद्यथा तस्य पाकमूले पील्वादि कर्णादिभ्यः कुणब्जाहचौ इत्यतः पक्षात्तिः इत्यत्र मूले इत्यनुवर्तते पाके इति निवृत्तम् इति भाष्यकृता उक्तम्। अत्रापि प्रसंगात् एकयोगनिर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति परिभाषार्थः परिभाषा अर्थतः उट्टङ्किता इति स्पष्टम् अस्माभिः ज्ञातुं शक्यते। एवम् एतावत्पर्यन्तम् एकयोगनिर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति परिभाषा अर्थ उदाहरणादिभिः सह स्फुटतया ज्ञाता। इतः परं क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषाम् अध्यापयामि। क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषा एकयोगनिर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति परिभाषायाः अपवादभूता। अतः एषा पूर्वपरिभाषा विरुद्धम् अर्थं बोधयति इति ज्ञातव्यम्। एकयोगनिर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति परिभाषा उत्सर्गभूता क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषा तु तदपवादभूता इत्यपि वक्तुं शक्यते। अत्र अवतारिकाग्रन्थं विचारयामः। पूर्वम् एकयोगनिर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति परिभाषा व्याख्याता खलु। यदि सा परिभाषा अंगीक्रियते तदा औतोंशसोः इति सूत्रे भाष्ये यदुक्तम् अलुगधिकारः प्रागनङः उत्तरपदाधिकारः प्रागङ्गाधिकारात् इति तेन भाष्येण सह विरोधो भवति। यदि एकयोगनिर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति परिभाषा अंगीक्रियते तदा कथं अलुगुत्तरपदे इत्यत्र अलुक् इति पदं किञ्चित् दूरम् अनुवर्तते उत्तरपदे इति ततः परमप्यनुवर्तते इति भाष्यकारेण उक्तं संगच्छेत इति शङ्का वर्तते। एवमेव सिद्धान्तकौमुद्यामपि उक्तम् अलुगधिकारः अलुगुत्तरपदे इति सूत्रे सिद्धान्तकौमुद्याम् उक्तम् अलुगधिकारः प्रागनङः उत्तरपदाधिकारस्तु आपादसमाप्तेः इति एतादृश ग्रन्थसन्दर्भैः सह विरोधः भवति यदि सा परिभाषा अंगीक्रियते इति शङ्का। तत्र तदेव किञ्चित् विस्तरेण पश्यामः चेत् अलुगुत्तरपदे इति सूत्रे अलुक् उत्तरपदे इति पदयोः एकयोगनिर्दिष्टत्वम् अस्ति। उक्तं खलु उत्तरपदे परे अलुग् विधीयते अतः निमित्तनिमित्तिभावरूपसम्बन्धेन सम्बद्धे ते पदे एकयोगनिर्दिष्टत्वात् सहैव प्रवृत्तिः निवृत्तिर्वा वक्तव्या। तथा सति अलुगधिकारः
आनङ्कृतोद्वन्द्वे इत्यतः प्रागेव उत्तरपदाधिकारस्तु प्रागङ्गाधिकारात् इति तयोः पृथक् पृथक् अधिकारकथनम्। अधिकारः नाम अनुवृत्तिकथनं न संगच्छते इति शंका जायते। एवमेव संख्याव्ययादेर्ङीप् इति सूत्रे संख्याव्ययादेः इति पदेन संख्यादेः अव्ययादेः इत्यनयोः निर्देशः कृतः वर्तते। इत्युक्ते संख्याव्ययादेः इत्यनेन संख्यादेः अव्ययादेः इति पदयोः निर्देशः कृतः वर्तते। इदानीं एकयोगनिर्दिष्टयोः तयोः मध्ये दामहायनान्ताच्च इति सूत्रे संख्यादेः इत्यनुवर्तते, अव्ययादेः इति निवृत्तम् इति उच्यते भाष्ये, अनन्तरं सिद्धान्तकौमुद्यादिषु च। तदपि अनुपपन्नमेव यदि एकयोगनिर्दिष्टानाम् इति परिभाषा स्वीक्रियेत इति शंका वर्तते। तादृश शंका समाधानाय अवतारिता क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषा। अस्याः परिभाषायाः अर्थः अत्र क्वचिदेकदेशोऽप्यनुवर्तते इत्यत्र पूर्व परिभाषा संबंधेन एकयोगनिर्दिष्टानाम् इति पदम् अध्याहर्तव्यम्। तेन एकयोगनिर्दिष्टानाम् इत्युक्ते परस्परान्वितार्थकपदानाम् एकदेशोऽपि क्वचिदनुवर्तते, न तु पदद्वयं पदत्रयं वा संपूर्णम् अनुवर्तते इति नियमो नास्ति। क्वचित् कदाचित् एकदेशोऽपि अनुवर्तते इति परिभाषार्थः। अत्र क्वचिदेकदेशोऽप्यनुवर्तते इत्यत्र अपि पूर्वोक्तार्थसमुच्चायकः। पूर्वोक्तार्थः इत्युक्ते पूर्वपरिभाषोक्तार्थः। अर्थात् एकयोगनिर्दिष्टानि पदानि सर्वत्र सहैव अनुवर्तन्ते, सहैव वा निवर्तन्ते च। क्वचित्तु तयोः एकदेशोऽपि प्रवर्तते निवर्तते च इति भावः। पूर्वपरिभाषोक्तार्थमपि समुच्चेतुम् अत्र अपि शब्दः प्रयुक्तः। इयं परिभाषा एकयोगनिर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति परिभाषायाः अपवादभूता इति पूर्वमेव अस्माभिः गृहीतं वर्तते। इदानीं अन्यापि शंका भवति। पूर्वपरिभाषया सहैव अनुवृत्तिः सहैव वा निवृत्तिः इत्युक्तम्। अनया परिभाषया प्रकृतपरिभाषया एकदेशानुवृत्तिरपि भवति इत्युक्तम्। इदानीं क्वचित् एकदेशानुवृत्तिः क्वचित् समुदायानुवृत्तिः इत्युक्ते कथं व्यवस्था स्वीकार्या इति तत्र सन्देहो भवति। क्वचित् एकदेशोऽप्यनुवर्तते इत्युक्ते क्व एकयोगनिर्दिष्टानां क्व एकयोगनिर्दिष्टानां सहैव अनुवृत्तिः क्व एकयोगनिर्दिष्टानाम् एकदेशानुवृत्तिः इति शंका वर्तते। तादृशशंकायाः समाधानं तु एवं अस्माभिः वैयाकरणैः एवं एव स्वीकर्तव्यम्। अस्माकम् इच्छानुसारेण न, यतोहि वयं लक्षणैकचक्षुष्काः। अस्माभिः किमपि स्वतन्त्रतया निर्णेतुं न शक्यते। लक्ष्यैकचक्षुष्काः शास्त्रकाराः पाणिनि कात्यायन पतञ्जलि प्रभृतयः। तत्र पाणिनिः सूत्रकर्ता, अनन्तरं कात्यायनः, अनन्तरं भाष्यकारः एते लक्ष्यैकचक्षुष्काः। तेषां वचनम् अनुसृत्य
व्यवस्था कर्तव्या इत्युक्ते ते अत्र एकदेशः अनुवर्तते इत्युक्ते अस्माभिः एकदेशे एव अनुवर्तते इति स्वीकार्यं। सहैव अनुवर्तते इति यदि उच्येत सहैव अनुवृत्तिः इति स्वीकार्यम्। अतः तेषाम् इच्छानुसारेण तेषां व्याख्यानानुसारेणैव अत्र कदा एकदेशानुवृत्तिः कदा समुदायानुवृत्तिः इति निर्णयः ज्ञातुं शक्यते, न स्वतन्त्रतया अस्माभिः ज्ञातुं शक्यते। इदानीम् अस्याः परिभाषायाः प्रवृत्तौ कैयटाशयः अन्यथा वर्तते। तदर्थं तन्मूलभूतभाष्यञ्च परिशीलयामः, तद्व्याख्यानं कैयटं च परिशीलयामः। तत्र एकयोगनिर्दिष्टपक्षात्तिः इति सूत्रभाष्यस्थप्रदीपानुसारेण कैयटस्य आशयः एवं ग्रहीतुं शक्यते। अत्र एकयोगनिर्दिष्टानां क्वचिदेकदेशोऽप्यनुवर्तते इत्यत्र एकयोगनिर्दिष्टानाम् इति पदे बहुव्रीहिगर्भकर्मधारयः आश्रयणीयः। इदानीं पुनः एकवारं वदामि, परिभाषास्वरूपं तु क्वचिदेकदेशोऽप्यनुवर्तते इत्येव वर्तते, तथापि उत्सर्ग अनुसारेण एकयोगनिर्दिष्टानाम् इति पदं अत्र सम्बध्यते इति वा अध्याह्रियते इति वा पूर्वमुक्तं खलु। अतश्च परिभाषायाः सर्वस्याः स्वरूपं तु एवं भवति, एकयोगनिर्दिष्टानां क्वचिदेकदेशोऽप्यनुवर्तते इति। तत्र एकयोगनिर्दिष्टानाम् इति पदे बहुव्रीहिगर्भकर्मधारयः आश्रयणीयः। तथा च अयं विग्रहः एकस्मिन् अर्थे योगः सम्बन्धः कीदृशसम्बन्धः एकार्थीभावेन सम्बन्धः येषान्ते एकयोगाः इति प्रथमतः बहुव्रीहिसमासः, अनन्तरम् एकयोगाश्च ते निर्दिष्टाश्च एकयोगनिर्दिष्टाः इति बहुव्रीहिगर्भकर्मधारयः सम्पद्यते। तेन एकार्थीभावेन निर्दिष्टानां मध्ये क्वचित् एकदेशः अनुवर्तते इति परिभाषायाः अर्थः फलति। तेन एषा परिभाषा समासविषये एव प्रवर्तते, न तु वाक्यविषये। पृथक् पृथक् पदानि यत्र सन्ति तादृशपदसमूहविषये एकदेशः अनुवर्तते वा न वा इत्यत्र इयं परिभाषा न नियामिका, किन्तु समासस्थले तत्रापि द्वन्द्वसमासेन निर्दिष्टयोः पदयोः एकदेशः क्वचिदनुवर्तते इति बोधनायैव इयं परिभाषा आगता इति कैयटस्य आशयः। यथा संख्याव्ययादेर्ङीप् इति सूत्रे संख्याव्ययादेः इत्यनेन एकयोगनिर्दिष्टयोः समुदायाभिधायि द्वन्द्वनिर्दिष्टयोः अपि संख्यादेः अव्ययादेः इति पदयोः संख्यादेः इति एकदेशमात्रम् अनुवर्तते, अव्ययादेः इति तु निवर्तते इति पक्षात्तिः इति सूत्रस्थ कैयटस्य आशयः। इत्युक्ते संख्याव्ययादेर्ङीप् इत्यत्र संख्या अव्ययपदयोः प्रथमतः द्वन्द्वं कृत्वा अनन्तरम् आदिशब्देन सह समासः कृतः। द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति न्यायेन आदिशब्दः प्रत्येकं सम्बध्यते। तथा च संख्यादेः अव्ययादेः इति सिद्ध्यति। तथा च संख्याव्ययादेः इत्यनेन संख्यादेः अव्ययादेः इत्यनयोः द्वन्द्वनिर्देशः कृतः इति व्यवहारः इति अस्माभिः ग्राह्यम्। एतत् कैयटस्य मूलभूतं भाष्यं तत्र च कैयटग्रन्थं च परिशीलयामः। पक्षात्तिः इति सूत्रस्थभाष्यम् एवमस्ति। पक्षात्तिः इति सूत्रे प्रत्ययार्थनिर्देशो नास्ति, कस्मिन् अर्थे अयं तिप्रत्ययः भवति इति। अतः
वार्तिककारेण उक्तं मूले इति वक्तव्यं, पक्षस्य मूलं पक्षतिः इत्युक्तं वार्तिककारेण। ततः भाष्यकृता तत् प्रत्याख्यातं तत्तर्हि वक्तव्यं न वक्तव्यम् इत्यादिना। ततः मूले इति वर्तते इत्युक्तं। क्व प्रकृतम् इति शङ्कायां भाष्यकारेण उक्तं तस्य पाकमूले पील्वादि कर्णादिभ्यः कुणब्जाहचौ इति इत्यत्र मूले इति निर्दिष्टम् अस्ति। अनन्तरं शङ्का कृता यदि तदनुवर्तते पाकेपि प्राप्नोति, अर्थात् यदि मूले इत्यनुवर्तते तर्हि पाकशब्देन सह द्वन्द्वेन निर्दिष्टः वर्तते मूलशब्दः। यदि मूले इत्यनुवर्तते तर्हि पाकशब्दोऽप्यनुवर्तेत। तथा च पक्षशब्दात् मूलार्थे तिप्रत्ययो भवति, एवं पाकार्थेपि तिप्रत्ययः अनिष्टतया प्राप्नोति इति शङ्का कृता। तत्र भाष्यकारैः समाधानमुक्तं मूले इत्यनुवर्तते पाके इति निवृत्तम् इति। अनन्तरम् एकदेशिना शङ्का कृता कथं पुनः एकयोगनिर्दिष्टयोः एकदेशः अनुवर्तेत, एकदेशो वा निवर्तेत इति। तत्र एकयोगनिर्दिष्टानामपि एकदेशानुवृत्तिर्भवति। तद्यथा संख्याव्ययादेर्ङीप् इत्यतः दामहायनान्ताच्च इति सूत्रे संख्यादेः इत्यनुवर्तते, अव्ययादेः इति निवृत्तम् इति भाष्यग्रन्थः। अस्मात् भाष्यात् कथं पुनः एकयोग इति प्रतीकमादाय कैयटेन एवं व्याख्यातम् एकस्मिन् अर्थे योगः सम्बन्धः तेन निर्दिष्टयोः समुदायाभिधायि द्वन्द्वनिर्दिष्टयोः इत्यर्थः। द्वन्द्वस्य तदर्थस्य च एकत्वात् एकदेशानुवृत्तिः न संभवति इति प्रष्टुः भावः इति तत्र व्याख्यातं। तथा च कैयटो रीत्या द्वन्द्वनिर्देशस्थले एव अस्याः परिभाषायाः प्रवृत्तिः इति स्पष्टतया ज्ञातं। परन्तु प्रकृतग्रन्थकृदाशयः अन्यथा वर्तते। यदि कैयटोक्तरीत्या द्वन्द्वनिर्देशस्थले एव अस्याः परिभाषायाः प्रवृत्तिः अङ्गीक्रियेत तदा अलुगुत्तरपदे इत्यत्र तथा द्वन्द्वनिर्देश अभावेपि अलुगधिकारः प्रागणः इति एकदेशानुवृत्तिकथनम् असङ्गतं स्यात्। एवं औतोंशसोः इति सूत्रस्थभाष्यविरोधोऽपि भवति। तत्र अचिनो अम् अचिनवम् इत्यादौ आत्ववारणाय वासुप्यापिशलेः इत्यतः वाशब्दं विहाय सुपि इत्यस्य अनुवृत्तिम् उक्त्वा कथं पुनः एकयोगनिर्दिष्टानाम् एकदेशः अनुवर्तते एकदेशो न इति प्रश्ने एकयोगे च एकदेशानुवृत्तिः अन्यत्रापि एकयोगनिर्दिष्टानामपि एकदेशानुवृत्तिर्भवति, अन्यत्रापि न अवश्यमिहैव। क्वान्यत्र अलुगुत्तरपदे इत्यतः अलुगधिकारः प्रागणः उत्तरपदाधिकारः प्रागङ्गाधिकारात् इत्युक्तम्। यदि कैयटोक्त भावः परिभाषायाः स्वीक्रियते तदा अलुगुत्तरपदे इति सूत्रविषये एवं वासुप्यापिशलेः क्षम्यताम् अलुगुत्तरपदे वासुप्यापिशलेः इति सूत्रविषये द्वन्द्वनिर्देश अभावेपि एकदेशानुवृत्तिः भाष्यकारेण स्वीकृता। इदानीं तद्भाष्यम् असङ्गतं स्यात्, तेन विरोधः स्यात्। अतः द्वन्द्वनिर्देशस्थले समासं विना व्यासनिर्देशस्थले च क्वचित् एकदेशोऽप्यनुवर्तते इति परिभाषा प्रवर्तते एव इति प्रकृतग्रन्थकृदाशयः। अस्याः परिभाषायाः
एकयोगनिर्दिष्टानाम् इति पूर्वपरिभाषायाश्च मूलयुक्तिः अस्माभिः एवं ज्ञातुं शक्यते। स्वरितेनाधिकारः इति पाणिनिसूत्रम् अस्ति। स्वरितस्वरानुसारेण अर्थात यस्मिन् पदे स्वरितत्वप्रतिज्ञा कृता तत्पदम् उत्तरत्र अनुवर्तते इति अस्माभिः कौमुदीपठनकाले एव ज्ञातमस्ति। अतश्च स्वरितेनाधिकारः इति सूत्रानुसारेण इदं ज्ञायते समासैकदेशे वा अन्वितार्थकपदसमूहवर्तिनि एकस्मिन् पृथक् पदे वा यत्र स्वरितत्वप्रतिज्ञा कृता तत्र तन्मात्रमेव अनुवर्तते, यत्र पदसमुदाये स्वरितत्वप्रतिज्ञा कृता तत्र तत्सर्वमप्यनुवर्तते। एतद्युक्त्यनुसारेण सिद्धा एकयोगनिर्दिष्टानाम् इति परिभाषा, क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषा च। परन्तु एषा युक्तिः अस्माभिः ज्ञातुं न शक्यते। तत्र प्रतिज्ञानुनासिक्याः पाणिनीयाः इतिवत् अत्र स्वरितत्वप्रतिज्ञा पुनः कुत्र अस्ति कुत्र नास्ति इति तु एतत् लक्ष्यैकचक्षुष्क व्याख्यानानुसारेणैव अस्माभिः ज्ञातव्या भवति। इदानीम् एकयोगनिर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति परिभाषा, क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषा च कथं सिद्धा, तयोः प्रवृत्तिप्रदेशाः के, कुत्र भाष्ये एते परिभाषे निर्दिष्टे इत्यादिकं स्पष्टतया ज्ञातम् एतावत्पर्यन्तम्। एवं स्वरितत्वप्रतिज्ञाबलात् समस्तस्य वा एकदेशस्य वा अनुवृत्त्यादिकं भवति। एतद्वारा एव इमे परिभाषे सिद्धे इति च ज्ञातं। परन्तु अत्र इदमपि ज्ञातव्यं, कुत्र एकदेशे स्वरितत्वप्रतिज्ञा अस्ति कुत्र समस्ते पदे सा अस्ति इत्यादिकं तु लक्षणैकचक्षुष्कैः अस्माभिः स्वयं ज्ञातुं न शक्यते। केवलं लक्ष्यैकचक्षुष्काणां वार्तिककार भाष्यकारादीनां व्याख्यानवशादेव निर्णेतुं शक्यते। एतत् पदं कियद्दूरम् अनुवर्तते, कुतो निवर्तते इत्यादिकं सर्वमपि। अतः एतत् प्रामाणिक भाष्यकारादि व्याख्यानानुसारेणैव अनयोः परिभाषयोः प्रवृत्तिः कुत्र भवति कुत्र न भवति इत्यादिकं सर्वं ज्ञातव्यं भवति।